इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्य श्रव्य परान्तर्जालीय माध्यमेन 211,000,कोटिरूप्यतोप्यधिकानां विभिन्न विकास परियोजनानाम् आधारशिलां संस्थाप्य राष्ट्राय समर्पितवान्। प्रधानमन्त्रिणा कथितं यत् मेक इन इण्डिया इति योजनायाः समारम्भकारणात् भारतं विनिर्माणक्षेत्रे महाशक्तिः समभवत्। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना मन की बात इति कार्यक्रमस्य 10 वर्षपूर्त्यवसरे आकाशवाण्याः दूरदर्शनस्य प्रसारभारत्याः च कर्मचारिणां प्रयासाः प्रशंसिताः। जम्मूकश्मीरे तृतीयान्तिमचरणस्य विधानसभा निर्वाचनस्य प्रचारः अद्य सायंकाले सम्पन्नतामेष्यति। अपि च भारत बांग्लादेशयोः मध्ये प्रचाल्यमाणायाः द्वितीय निकष क्रिकेट क्रीडास्पर्धायाः तृतीय दिवसस्य क्रीडा आर्द्रताकारेण स्थगिता जाता। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना आकाशवाण्यां मन की बात इति कार्यक्रमस्य 14,100तम संस्करणस्य सम्बोधनं विहितम्। स्वीय मासिक प्रसारणावधौ प्रवदता प्रधानमन्त्रिणा कथितं यत् मेक इन इण्डिया इति योजनायाः समारम्भकारणात् भारतं विनिर्माणक्षेत्रे महाशक्तिः समभवत्। तेनोदीरितं यदनेन अभियानेन निर्धनाः मध्यमवर्गीयाः सूक्ष्म लघु मध्यमोद्योगाः लाभान्विताः समभवन्। तथैव अनेन अभियानेन प्रत्येकवर्गस्य जनेभ्यः स्वप्रतिभा प्रदर्शनार्थमपि अवसराः प्रकल्पिताः। श्रीमोदिना जनाः सम्प्रार्थिताः यत् ते आगामिषु उत्सवेषु मेक इन इण्डिया इत्यस्य उत्पादान् क्रयेयुः। आज भारत मैन्युफैक्चरिंग का पावर हाउस बना है। हर सेक्टर में देश का एक्सपोर्ट लगातार बढ़ रहा है। देश में एफडीआई का लगातार बढ़ना भी हमारे मेक इन इंडिया की सफलता की गाथा कह रहा है। त्योहारों के इस मौसम में आप फिर से अपना पुराना संकल्प भी जरूर दोहराइए। कुछ भी खरीदेंगे वो मेड इन इंडिया ही होना चाहिए। आपको अपने क्षेत्र में बने स्थानीय उत्पादों को ज्यादा से ज्यादा प्रमोट करना चाहिए। तेनोदीरितं यत् सूचना एवं प्रसारण मन्त्रालयेन प्रतिभां रचनात्मकतां च संवर्धयितुं क्रिएट इन इण्डिया इति विषयान्तर्गतं 25 समाह्वानानि समारब्धानि सन्ति। कार्यक्रमावधौ प्रधानमन्त्रिणा स्वच्छ भारताभियानस्य साफल्यमधिकृत्य जनाः एतस्मिन् भागग्रहणार्थं सम्प्रार्थिताः। प्रधानमन्त्रिणा एक पेड़ मां के नाम इत्यस्मिन् अभियाने भागग्रहणार्थं जनाः प्रोत्साहिताः। सममेव तेनोक्तं यदनेन समाजः अद्भुत परिणामान् प्राप्स्यति। श्रीमोदिना स्वीय मासिक प्रसारणे जलसंरक्षणार्थमपि बलं प्रदत्तम्। अमेरिका यात्रावधौ अमेरिकादेशेन अस्मदीय 300 प्राचीनकलाकृतयः प्रत्यर्पिताः इत्यपि तेन समुल्लिखितम्। प्रधानमन्त्रिणा मातृभाषाणां महत्वोपरि प्रवदता संथाली भाषायाः संरक्षणार्थं कृतप्रयासाः प्रशंसिताः। अद्य मन की बात इत्यस्मिन् प्रधानमन्त्रिणा श्रीमोदिना कथितं यत् संस्करणमिदं विशेषरूपेण भावनात्मकमस्ति। यतः अक्टूबर मासस्य 3 दिनाङ्के अस्य कार्यक्रमस्य 10 वर्षाणि पूर्णानि भविष्यन्ति। अवसरेऽस्मिन् प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना मन की बात इति कार्यक्रमस्य 10 वर्षपूर्त्यवसरे आकाशवाण्याः दूरदर्शनस्य प्रसारभारत्याः च कर्मचारिणां प्रयासाः प्रशंसिताः। मन की बात की 10 वर्ष की यात्रा ने एक ऐसी माला तैयार की है जिसमें हर एपिसोड के साथ नई गाथाएं, नए कीर्तिमान, नए व्यक्तित्व जुड़ जाते हैं। मैं आज दूरदर्शन, प्रसार भारती और ऑल इंडिया रेडियो से जुड़े सभी लोगों की भी सराहना करूंगा। उनके अथक प्रयासों से मन की बात इस महत्वपूर्ण पड़ाव तक पहुंचा है। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्य श्रव्य परान्तर्जालीय माध्यमेन 211,000,कोटिरूप्यतोप्यधिकानां विभिन्न विकास परियोजनानाम् आधारशिलां संस्थाप्य राष्ट्राय समर्पितवान्। प्रधानमन्त्रिणा जनपद न्यायालय स्वर्गेटयोः मध्ये पुणे मेट्रो खण्डस्यापि उद्घाटनं विहितम्। अवसरेऽस्मिन् प्रधानमन्त्रिणा प्रोक्तं यत् एताः परियोजनाः नगरीय विकासार्थं सार्थक्यः भविष्यन्ति। सहैव महाराष्ट्रिय जनानां जीवनं सरलीकर्तुमपि महतीं भूमिकाम् आविष्करिष्यन्ति।
सोलापुर विमानपत्तनस्य जीर्णोद्धारम् आलक्ष्य श्रीमोदिना कथितं यदनेन संयोजकतायाम् उल्लेखनीय वृद्धिः भविष्यति तथैव पण्ढरपुरे धार्मिक पर्यटनेऽपि महनीय वृद्धिः भविष्यति। अत्रान्तरे श्रीमोदिना बिडकिन औद्योगिक क्षेत्रस्यापि उद्घाटनं विहितम्। तेनोदीरितं यत् अनया परियोजनया क्षेत्रे सहस्रशाः वृत्त्यवसराः समुत्पन्नाः भविष्यन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। जम्मूकश्मीरे कठुआ जनपदस्य सुदूरवर्ती ग्रामे जायमाने अभियाने अद्य एकः आतंकी व्यापादितः। आकाशवाण्याः जम्मू संवाददात्रा संसूचितं यत् अद्य मध्याह्ने कठुआ जनपदस्य कोगमण्डली स्थले आतंकवादिनः शवः सम्प्राप्तः। द्वितीयदिनेऽपि ग्रामे व्यापक अन्वेषणाभियानं यथावस्थमेव प्रचलति। जम्मूक्षेत्रस्य अतिरिक्त आरक्षक महानिदेशकेन आनन्द जैनेन विज्ञापितं यत् आतंकवादिनाम् उपस्थितेः सूचना प्राप्त्यनन्तरं शनिवासरे सायंकाले ग्रामे अन्वेषणाभियानं प्रचालितम् आसीत्। ऋतुविज्ञान विभागेन आगामिषु 5-6 दिवसेषु देशस्य पूर्वोत्तरभागेषु अतिवृष्टेः अनुमानं व्यक्तीकृतम्। विभागानुसारम् ओडिशायाम् अद्य तथैव अक्टूबर मासस्य प्रथमदिनाङ्कात् पञ्चमदिनाङ्कपर्यन्तम् असम, मेघालय, नागालैंड, मणिपुर, मिजोरम, त्रिपुरा, अरुणाचल प्रदेशेषु च अतिवृष्टिः सम्भाव्यते। जम्मूकश्मीरे तृतीयान्तिमचरणस्य विधानसभा निर्वाचनस्य प्रचारः अद्य सायंकाले सम्पन्नतामेष्यति। जम्मूमण्डलस्य 24 विधानसभा आसनानां समेत्य केन्द्रशासित प्रदेशस्य 40 विधानसभा क्षेत्रेषु अक्टूबर मासस्य प्रथमदिनाङ्के मतदानं भविष्यति। अद्य विश्व हृदय दिवसः आचर्यते। हृदयरोगाणां विषये जागरूकतां जनयितुं वैश्विकरूपेण हृदय स्वास्थ्य प्रवर्धनार्थं च प्रतिवर्षं सितम्बर मासस्य 29 दिनाङ्के अयं दिवसः समाचर्यते। अस्य दिवसस्य विषयः अस्ति यूज हर्ट फॉर एक्शन। अस्मिन् अवसरे केन्द्रीय अल्पसंख्यक संसदीय कार्याणां मन्त्री किरेन रिजिजुः इंडिया गेटतः नवदिल्ली नगरस्य भारत मण्डपं पर्यन्तं 3 किलोमीटर मितस्य मैराथन इति पदयात्राध्वजं प्रदर्श्य प्रारम्भं कृतवान्। अस्मिन्नवसरे सः जनेभ्यः हृदयस्वास्थ्यस्य प्रचारार्थम् आग्रहम् अपि विहितवान्। केन्द्रीय सूचना प्रसारण मन्त्री अश्विनी वैष्णवः उक्तवान् यत् विश्वस्य सर्वेषां देशानाम् अपेक्षया भारतस्य आर्थिकदशा सर्वाधिका प्रबला अस्ति। अद्य नवदिल्ल्यां संकल्प ट्रस्ट फाउण्डेशन द्वारा आयोजित व्याख्यानमालायां 10 संस्करणस्य सत्रं सम्बोधयन् श्रीवैष्णवः अवदत् यत् अन्यदेशानां तुलनायां भारते उच्चवृद्धेः, मुद्रास्फीतेः च न्यूनता वर्तते। सममेव असौ आर्थिकविकासाय 4 स्तम्भानामपि उल्लेखनं कृतवान्। कानपुर नगरस्य ग्रीन पार्क क्रीडाङ्गणे भारत बांग्लादेश देशयोः मध्ये प्रचाल्यमाणायाः द्वितीय निकष क्रिकेट क्रीडा स्पर्धायाः तृतीय दिवसस्य क्रीडा आर्द्रताकारेण स्थगिता जाता। बांग्लादेश देशेन प्रथमदिने 3 क्रीडकानां हानिपुरस्सरं 7,100 धावनाङ्काः विनिर्मिताः। अस्याः क्रीडायाः प्रथमदिवसे मोमिनु लहकः 40 अपि च मुशफिकुर रहीमः 6 धावनाङ्कान् निर्मितवान्। ह्यः द्वितीय दिवसस्य क्रीडापि वर्षाकारणात् बाधिता जाता। अस्यां श्रृङ्खलायां भारतदलम् अग्रणी अस्ति। ध्यातव्यम् अस्ति यत् अस्याः श्रृङ्खलायाः प्रथमे द्वन्द्वे भारतेन बांग्लादेशदलं 80-200 धावनाङ्कैः पराजितम् आसीत्। प्रसारभारत्याः अध्यक्षेण नवनीत सहगल इत्यमुना मन की बात इति संबोधन कार्यक्रमे प्रसारभारत्याः ऑल इंडिया रेडियो इत्यस्य दूरदर्शनस्य च श्लाघायै प्रधानमन्त्रिणे श्रीनरेन्द्रमोदिने स्वीय कार्तज्ञं प्रकटीकृतम्। एकवारं पुनः मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अद्य दृश्यश्रव्यपरान्तर्जालीय माध्यमेन 211 कोटि रूप्यतोप्यधिकानां विभिन्न विकास परियोजनानाम् आधारशिलां संस्थाप्य राष्ट्राय समर्पितवान्।
प्रधानमन्त्रिणा कथितं यत् मेक इन इंडिया इति योजनायाः समारम्भकारणात् भारतं विनिर्माणक्षेत्रे महाशक्तिः समभवत् इति वार्ताः।